नमस्कारः शुभ सायं सर्वेपि कुशलिनः इति अहं भावयामि सर्वेभ्यः शिवरात्रि पर्वणः शुभाशयाः शब्द धातु परिचय कक्षायां भवतां सर्वेषां स्वागतमस्ति वयम् अद्य शब्दानां एवमेव धातूनां अभ्यासं वयं कुर्मः आदौ कक्षायाः आरम्भे वयं प्रार्थनां कुर्मः प्रार्थनां कृत्वा कक्षायाः आरम्भं कुर्मः सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। नमस्कारः शब्दधातु परिचय कक्षायां भवतां सर्वेषां स्वागतमस्ति। गतेभ्यः दिनेभ्यः वयं शब्दानां एवमेव धातूनां वयं कंठस्थं एवं च तस्य विषये पठन्तः स्मः। अद्यापि वयं शब्दानां एवमेव धातूनां विषये अध्ययनं कुर्मः। आदौ वयं अद्य शब्दानां पठनं कुर्मः, नाम सुबन्तानां पठनं कुर्मः। गतासु कक्षासु वयं सामान्यतया प्रथम सोपाने विद्यमानान् सर्वान् धातून् शब्दान् वयं पठितवन्तः। अद्य वयं द्वितीय स्तरे विद्यमानान् शब्दान् पठामः, नाम सरलात् कठिनं प्रति इति अस्माकं नियमः अस्ति। सरल धातून् वयं शब्दान् वयं पठितवन्तः, इदानीं वयं किञ्चित् कष्टकरं कष्टकरान् शब्दान् वयं पठामः। आरम्भं कुर्मः। अहं वदामि, भवन्तः अनुवदन्तु, द्विवारं वदन्तु। चकारान्तः पुंलिङ्ग जलमुच् शब्दः, जकारान्तः पुंलिङ्गः जलमुच् शब्दः, जकारान्तः पुंलिङ्गः जलमुच् शब्दः। जलमुक् जलमुचौ जलमुचः इति प्रथमा, जलमुक् जलमुचौ जलमुचः इति प्रथमा। द्विवारं जलमुचः इति प्रथमा। हे जलमुक् हे जलमुचौ हे जलमुचः इति संबोधना, हे जलमुक् हे जलमुचौ हे जलमुचः इति संबोधना, हे जलमुक् हे जलमुचौ हे जलमुचः इति संबोधना। जलमुचं जलमुचौ जलमुचः इति द्वितीया, जलमुचं जलमुचौ जलमुचः इति द्वितीया, जलमुचं जलमुचौ जलमुचः इति तृतीया, जलमुच जलमुभ्यां जलमुभिः इति तृतीया, जलमुच जलमुभ्यां जलमुभिः इति तृतीया, जलमुच जलमुभ्यां जलमुभिः इति तृतीया, जलमुचे जलमुभ्यां जलमुभ्यः इति चतुर्थी, जलमुचे जलमुभ्यां जलमुभ्यः इति चतुर्थी, जलमुचे जलमुभ्यां जलमुभ्यः इति चतुर्थी, जलमुचः जलमुभ्यां जलमुभ्यः इति पञ्चमी, जलमुचः जलमुभ्यां जलमुभ्यः इति पञ्चमी, जलमुचः जलमुभ्यां जलमुभ्यः इति पञ्चमी, जलमुचः जलमुचोः जलमुचाम् इति षष्ठी, जलमुचः जलमुचोः जलमुचाम् इति षष्ठी, जलमुचः जलमुचोः जलमुचाम् इति षष्ठी, जलमुचि जलमुचोः जलमुक्षु इति सप्तमी, जलमुचि जलमुचोः जलमुक्षु इति सप्तमी, जलमुचि जलमुचोः जलमुक्षु इति सप्तमी। उत्तमम्। एतेषु दिनेषु वयं केवलं नाम अजन्तशब्दानां पठनं कृतवन्तः, नाम अधिकतया अकारान्तः आकारान्तः इकारान्तः उकारान्तः इति।
इदानीं वयं हलन्तशब्दानां पठनं कुर्मः। पश्यन्तु अत्र शब्दस्य अन्ते कः नाम कीदृशान्तशब्दः अस्ति एषः चकारान्तशब्दः अस्ति जलमुच् इति शब्दः। तर्हि जलमुच् इत्यस्य कः अर्थः नाम मेघः इत्यस्मिन् अर्थे अस्ति एषः शब्दः। अतः जलमुक् नाम कः अर्थः नाम मेघः इत्यर्थः। एषः हलन्तशब्दः अस्ति नाम हलन्तशब्देन हलन्ताक्षरेण एतस्य अन्तः नाम अकारान्त यथा आसीत् तथैव एतद् भवति चकारान्त पुंलिङ्गशब्दः अस्ति। पुनः एकवारं वयं वदामः चकारान्त पुंलिङ्ग जलमुच् शब्दः। जलमुक् जलमुचौ जलमुचः इति प्रथमा। जलमुक् जलमुचौ जलमुचः इति प्रथमा। हे जलमुक् हे जलमुचौ हे जलमुचः इति संबोधना। हे जलमुक् हे जलमुचौ हे जलमुचः इति संबोधना। जलमुचं जलमुचौ जलमुचः इति द्वितीया। जलमुचं जलमुचौ जलमुचः इति द्वितीया। जलमुचा जलमुभ्यां जलमुग्भिः इति तृतीया। जलमुचा जलमुभ्यां जलमुग्भिः इति तृतीया। जलमुचे जलमुभ्यां जलमुभ्यः इति चतुर्थी। जलमुचे जलमुभ्यां जलमुभ्यः इति चतुर्थी। जलमुचः जलमुभ्यां जलमुभ्यः इति पञ्चमी। जलमुचः जलमुभ्यां जलमुभ्यः इति पञ्चमी। जलमुचः जलमुचोः जलमुचाम् इति षष्ठी। जलमुचः जलमुचोः जलमुचाम् इति षष्ठी। जलमुचः जलमुचोः जलमुचाम् इति षष्ठी। जलमुचि जलमुचोः जलमुक्षु इति सप्तमी। जलमुचि जलमुचोः जलमुक्षु इति सप्तमी। जलमुचि जलमुचोः जलमुक्षु उत्तमम्। एवमेव पयोमुच् इति शब्दः अस्ति। एवमेव सुवाच् इति शब्दः अपि समानः भवति। पयोमुच् इति शब्दस्य अर्थः अपि भवति मेघः इत्यस्मिन्नेव अर्थे अस्ति। सुवाच् इति शब्दस्य अर्थः भवति यः उत्तमतया भाषणं करोति। यः उत्तमतया भाषणं करोति सः भवति सुवाच् इति भवति। अतः एतद् शब्दद्वयमपि जलमुच् शब्दवत् भवति। एकवारं पयोमुच् शब्दस्य अभ्यासं कुर्मः वा। चकारान्त पुंलिङ्ग पयोमुच् शब्दः। चकारान्तः पुंलिङ्गः पयोमुच् शब्दः। पयोमुक् पयोमुचौ पयोमुचः इति प्रथमा। पयोमुक् पयोमुचौ पयोमुचः इति प्रथमा। हे पयोमुक् हे पयोमुचौ हे पयोमुचः इति संबोधना। हे पयोमुक् हे पयोमुचौ हे पयोमुचौ हे पयोमुचः इति संबोधना। पयमुचं पयमुचौ पयमुचः इति द्वितीया। पयमुचं पयमुचौ पयमुचः इति द्वितीया। पयोमुचा पयोमुभ्यां पयोमुग्भिः इति तृतीया। पयोमुचा पयोमुभ्यां पयोमुग्भिः इति तृतीया। पयोमुचे पयोमुभ्यां पयोमुभ्यः इति तृतीया। पयोमुचा पयोमुभ्यां पयोमुग्भिः इति तृतीया। पयोमुचे पयोमुभ्यां पयोमुभ्यः इति तृतीया चतुर्थी। पयोमुचे पयोमुभ्यां पयोमुभ्यः इति चतुर्थी। पयोमुचः पयोमुभ्यां पयोमुभ्यः इति पञ्चमी। पयोमुचः पयोमुभ्यां पयोमुभ्यः इति पञ्चमी। पयोमुचः पयोमुचोः पयोमुचाम् इति षष्ठी। पयोमुचः पयोमुचोः पयोमुचाम् इति षष्ठी।
पयोमुची पयोमुचोः पयोमुक्षु इति सप्तमी। पयमुचि पयमुचोः पयमुक्षु इति सप्तमी। समीचीनम्। एवमेव सुवाच् शब्दः अपि समानः भवति। यथा जलमुक् जलमुच् शब्दः अस्ति तथैव एतयोः शब्दयोः पठनं भवति। एवमेव वयम् इदानीम् अग्रिमम् एकम् अन्यदेकं शब्दं पठामः, जकारान्तशब्दं पठामः। यथा अत्र चकारान्तशब्दः आसीत् तथैव एषः जकारान्तशब्दः अस्ति। जकारान्तः पुंलिङ्ग वणिज् शब्दः। जकारान्त पुंलिङ्गः वणिक् शब्दः। जकारान्त पुंलिङ्गः वणिक् शब्दः। वणिक् वणिजौ वणिजः इति प्रथमा। वणिक् वणिजौ वणिजः इति प्रथमा। वणिक् वणिजौ वणिजः इति प्रथमा। हे वणिक् हे वणिजौ हे वणिजः इति सम्बोधना। हे वणिक् हे वणिजौ हे वणिजः इति सम्बोधना। हे वणिक् हे वणिजौ हे वणिजः इति सम्बोधना। वणिजं वणिजौ वणिजः इति द्वितीया। वणिजं वणिजौ वणिजः इति द्वितीया। वणिजं वणिजौ वणिजः इति द्वितीया। वणिजा वणिभ्यां वणिभिः इति तृतीया। वणिजा वणिभ्यां वणिभिः इति तृतीया। वणिजा वणिभ्यां वणिभिः इति तृतीया। वणिजे वणिभ्यां वणिभ्यः इति चतुर्थी। वणिजे वणिभ्यां वणिभ्यः इति चतुर्थी। वणिजे वणिभ्यां वणिभ्यः इति चतुर्थी। वणिजः वणिभ्यां वणिभ्यः इति पञ्चमी। वणिजः वणिभ्यां वणिभ्यः इति पञ्चमी। वणिजः वणिभ्यां वणिभ्यः इति पञ्चमी। वणिजः वणिजोः वणिजाम् इति षष्ठी। वणिजः वणिजोः वणिजाम् इति षष्ठी। वणिजः वणिजोः वणिजाम् इति षष्ठी। वणिजि वणिजोः वणिक्षु इति सप्तमी। वणिजि वणिजोः वणिक्षु इति सप्तमी। वणिजि वणिजोः वणिक्षु इति सप्तमी। समीचीनम्। पुनः एकवारं वदामः, जकारान्तः पुंलिङ्ग वणिज् शब्दः। जकारान्त पुंलिङ्गः वणिज् शब्दः। वणिक् वणिजौ वणिजः इति प्रथमा। वणिक् वणिजौ वणिजः इति प्रथमा। हे वणिक् हे वणिजौ हे वणिजः इति सम्बोधना। हे वणिक् हे वणिजौ हे वणिजः इति सम्बोधना। वणिजं वणिजौ वणिजः इति द्वितीया। वणिजं वणिजौ वणिजः इति द्वितीया। वणिजा वणिभ्यां वणिभिः इति तृतीया। वणिजा वणिभ्यां वणिभिः इति तृतीया। वणिजे वणिभ्यां वणिभ्यः इति चतुर्थी। वणिजे वणिभ्यां वणिभ्यः इति चतुर्थी। वणिजः वणिभ्यां वणिभ्यः इति पञ्चमी। वणिजः वणिभ्यां वणिभ्यः इति पञ्चमी। वणिजः वणिजोः वणिजाम् इति षष्ठी। वणिजः वणिजोः वणिजाम् इति षष्ठी। वणिजि वणिजोः वणिक्षु इति सप्तमी। वणिजि वणिजोः वणिक्षु इति सप्तमी। उत्तमम्। वणिक् इत्यस्य अर्थः भवति व्यापारी इत्यस्मिन् अर्थे अस्ति। एवमेव भिषज् इति शब्दः समानः समानानि रूपाणि भवन्ति। भिषज् भिषज् नाम वैद्यः इत्यस्मिन् अर्थे अस्ति। हुतभुज् इति शब्दस्य अर्थः भवति अग्नि इत्यस्मिन् अर्थे एतस्य अर्थः भवति। अनन्तरं भवति ऋत्विज् शब्दः। ऋत्विज् शब्दः एतस्य अर्थः भवति पुरोहितः इत्यस्मिन् अर्थे भवति। एते सर्वेपि शब्दाः वणिज् शब्दवत् चलन्ति। यथा वणिज् शब्दस्य रूपाणि भवन्ति तथैव एतेषां बिषज् हुतमुज् ऋत्विज् एतेषां शब्दानामपि समानं रूपं समानानि रूपाणि भवन्ति। तर्हि वयम् इतोपि एकस्य शब्दस्य पठनं कुर्मः, तकारान्तः पुंलिङ्ग मरुत् शब्दः।
तकारान्त पुंलिङ्गः मरुत्शब्दः तकारान्त पुंलिङ्गः मरुत्शब्दः मरुत् मरुतौ मरुतः इति प्रथमा मरुत् मरुतौ मरुतः इति प्रथमा मरुत् मरुतौ मरुतः इति प्रथमा हे मरुत् हे मरुतौ हे मरुतः इति संबोधना हे मरुत् हे मरुतौ हे मरुतः इति संबोधना हे मरुत् हे मरुतौ हे मरुतः इति संबोधना मरुतं मरुतौ मरुतः इति द्वितीया मरुतं मरुतौ मरुतः इति द्वितीया मरुतं मरुतौ मरुतः इति तृतीया मरुता मरुद्भ्यां मरुद्भिः इति तृतीया मरुता मरुद्भ्यां मरुद्भिः इति तृतीया मरुता मरुद्भ्यां मरुद्भिः इति तृतीया मरुते मरुद्भ्यां मरुद्भ्यः इति चतुर्थी मरुते मरुद्भ्यां मरुद्भ्यः इति चतुर्थी मरुते मरुद्भ्यां मरुद्भ्यः इति चतुर्थी मरुतः मरुद्भ्यां मरुद्भ्यः इति पञ्चमी मरुतः मरुद्भ्यां मरुद्भ्यः इति पञ्चमी मरुतः मरुद्भ्यां मरुद्भ्यः इति पञ्चमी मरुतः मरुतोः मरुताम् इति षष्ठी मरुतः मरुतोः मरुताम् इति षष्ठी मरुतः मरुतोः मरुताम् इति षष्ठी मरुति मरुतोः मरुत्सु इति सप्तमी मरुति मरुतोः मरुत्सु इति सप्तमी मरुति मरुतोः मरुत्सु इति सप्तमी उत्तमम् मरुत् शब्दस्य अर्थः भवति वायुः इत्यस्मिन् अर्थे अस्ति विंड इत्यस्मिन् अर्थे एतस्य प्रयोगः अस्ति एवमेव यथा मरुत् शब्दः अस्ति तथैव भूभृत् शब्दः इन्द्रजत् शब्दः एवमेव विश्वजित् शब्दः ददत् शब्दः दधत् शब्दः एते सर्वेपि शब्दाः मरुत् शब्दवत् एव भवन्ति तेपि शब्दाः पुंलिङ्गे सन्ति पुनः एकवारं मरुत् शब्दमेव वयं वदामः तकारान्तः पुंलिङ्गः मरुत् शब्दः तकारान्तः पुंलिङ्गः मरुत् शब्दः मरुत् मरुतौ मरुतः इति प्रथमा मरुत् मरुतौ मरुतः इति प्रथमा हे मरुत् हे मरुतौ हे मरुतः इति संबोधना हे मरुत् हे मरुतौ हे मरुतः इति संबोधना मरुतं मरुतौ मरुतः इति द्वितीया मरुतं मरुतौ मरुतः इति द्वितीया मरुता मरुद्भ्यां मरुद्भिः इति तृतीया मरुता मरुद्भ्यां मरुद्भिः इति तृतीया मरुते मरुद्भ्यां मरुद्भ्यः इति चतुर्थी मरुते मरुद्भ्यां मरुद्भ्यः इति चतुर्थी मरुतः मरुद्भ्यां मरुद्भ्यः इति पञ्चमी मरुतः मरुद्भ्यां मरुद्भ्यः इति पञ्चमी मरुतः मरुतोः मरुताम् इति षष्ठी मरुतः मरुतोः मरुताम् इति षष्ठी मरुति मरुतोः मरुत्सु इति सप्तमी मरुति मरुतोः मरुत्सु इति सप्तमी तकारान्तः पुंलिङ्गः विश्वजित् शब्दः तकारान्तः पुंलिङ्गः विश्वजित् शब्दः विश्वजित् विश्वजितौ विश्वजितः इति प्रथमा विश्वजित् विश्वजितौ विश्वजितः इति प्रथमा हे विश्वजित् हे विश्वजितौ हे विश्वजितः इति द्वितीया इति संबोधना हे विश्वजित् हे विश्वजितौ हे विश्वजितः इति संबोधना विश्वजितं विश्वजितौ विश्वजितः इति द्वितीया विश्वजितं विश्वजितौ विश्वजितः इति द्वितीया विश्वजिता विश्वजिद्भ्यां विश्वजिद्भिः इति तृतीया विश्वजिता विश्वजिद्भ्यां विश्वजिद्भिः इति तृतीया विश्वजिते विश्वजिद्भ्यां विश्वजिद्भ्यः इति चतुर्थी विश्वजिते विश्वजिद्भ्यां विश्वजिद्भ्यः इति चतुर्थी विश्वजितः विश्वजिद्भ्यां विश्वजिद्भ्यः इति पञ्चमी
विश्वजितः विश्वजित्यां विश्वजित्यः इति पञ्चमी। विश्वजितः विश्वजितोः विश्वजिताम् इति षष्ठी। विश्वजितः विश्वजितोः विश्वजिताम् इति षष्ठी। विश्वजिति विश्वजितोः विश्वजित्सु इति सप्तमी। विश्वजिति विश्वजित्सो विश्वजितोः विश्वजित्सु इति सप्तमी। उत्तमम्। एवमेव भूभृत् शब्दस्य इन्द्रजत् शब्दस्य एवमेव अन्येषां शब्दानामपि समानानि रूपाणि भवन्ति। इन्द्रजित् इति शब्दः इन्द्रजित् इति शब्दः अस्ति, विश्वजित् इन्द्रजित् इति शब्दः, तेषामपि प्रयोगः एवमेव मरुत् शब्दवत्तेव भवन्ति। तर्हि इतोपि एकं वयं नूतनं शब्दं पठामः, तकारान्तः पुंलिङ्ग धीमत् शब्दः। तकारान्तपुंलिङ्गः धीमत् शब्दः। तकारान्तपुंलिङ्गः धीमत् शब्दः। धीमान् धीमन्तौ धीमन्तः इति प्रथमा। धीमान् धीमन्तौ धीमन्तः इति प्रथमा। धीमान् धीमन्तौ धीमन्तः इति प्रथमा। हे धीमन्तौ हे धीमन्तः इति संबोधना। हे धीमन् हे धीमन्तौ हे धीमन्तः इति संबोधना। हे धीमन् हे धीमन्तौ हे धीमन्तः इति संबोधना। धीमन्तं धीमन्तौ धीमतः इति द्वितीया। धीमन्तं धीमन्तौ धीमतः इति द्वितीया। धीमन्तं धीमन्तौ धीमतः इति द्वितीया। धीमता धीमद्भ्यां धीमद्भिः इति तृतीया। धीमता धीमद्भ्यां धीमद्भिः इति तृतीया। धीमता धीमद्भ्यां धीमद्भिः इति तृतीया। धीमते धीमद्भ्यां धीमद्भ्यः इति चतुर्थी। धीमते धीमद्भ्यां धीमद्भ्यः इति चतुर्थी। धीमते धीमद्भ्यां धीमद्भ्यः इति चतुर्थी। धीमतः धीमद्भ्यां धीमद्भ्यः इति पञ्चमी। धीमतः धीमद्भ्यां धीमद्भ्यः इति पञ्चमी। धीमतः धीमद्भ्यां धीमद्भ्यः इति पञ्चमी। धीमतः धीमतोः धीमताम् इति षष्ठी। धीमतः धीमतोः धीमताम् इति षष्ठी। धीमतः धीमतोः धीमताम् इति षष्ठी। धीमती धीमतोः धीमत्सु इति सप्तमी। धीमति धीमतोः धीमत्सु इति सप्तमी। धीमति धीमतोः धीमत्सु इति सप्तमी। उत्तमम्। एवमेव बुद्धिमत् शब्दः धनवत् शब्दः भगवत् शब्दः कृतवत् शब्दः एते सर्वेपि शब्दाः धीमत् शब्दवत् भवन्ति। यथा धीमत् शब्दः अस्ति तथैव तेषाम् एतेषामपि रूपाणि भवन्ति। पुनः वयम् एकवारं धीमत् शब्दं वदामः। तकारान्तः पुंलिङ्ग धीमत् शब्दः। तकारान्तपुंलिङ्गः धीमत् शब्दः। धीमान् धीमन्तौ धीमन्तः इति प्रथमा। धीमान् धीमन्तौ धीमन्तः इति प्रथमा। हे धीमन् हे धीमन्तौ हे धीमन्तः इति संबोधना। हे धीमन् हे धीमन्तौ हे धीमन्तः इति संबोधना। धीमतं धीमन्तौ धीमतः इति द्वितीया। धीमन्तं धीमन्तौ धीमतः इति द्वितीया। धीमता धीमद्भ्यां धीमद्भिः इति तृतीया। धीमता धीमद्भ्यां धीमद्भिः इति तृतीया। धीमते धीमद्भ्यां धीमद्भ्यः इति चतुर्थी। धीमते धीमद्भ्यां धीमद्भ्यः इति चतुर्थी। धीमतः धीमद्भ्यां धीमद्भ्यः इति पञ्चमी। धीमतः धीमद्भ्यां धीमद्भ्यः इति पञ्चमी। धीमतः धीमतोः धीमताम् इति षष्ठी। धीमतः धीमतोः धीमताम् इति षष्ठी।
धीमति धीमतोः धीमत्सु इति सप्तमी। धीमति धीमतोः धीमत्सु इति सप्तमी। एवमेव बुद्धिमत् शब्दं वयम् एकवारं वदामः। तकारान्तः पुंलिङ्ग बुद्धिमत् शब्दः। तकारान्त पुंलिङ्गः बुद्धिमत् शब्दः। बुद्धिमान् बुद्धिमन्तौ बुद्धिमन्तः इति प्रथमा। बुद्धिमान् बुद्धिमन्तौ बुद्धिमन्तः इति प्रथमा। हे बुद्धिमन् हे बुद्धिमन्तौ हे बुद्धिमन्तः इति संबोधना। हे बुद्धिमन् हे बुद्धिमन्तौ हे बुद्धिमन्तः इति संबोधना। बुद्धिमन्तं बुद्धिमन्तौ बुद्धिमन्तः इति द्वितीया। बुद्धिमन्तं बुद्धिमन्तौ बुद्धिमतः इति द्वितीया। बुद्धिमता बुद्धिमद्भ्यां बुद्धिमद्भिः इति तृतीया। बुद्धिमता बुद्धिमद्भ्यां बुद्धिमद्भिः इति तृतीया। बुद्धिमते बुद्धिमद्भ्यां बुद्धिमद्भ्यः इति चतुर्थी। बुद्धिमते बुद्धिमद्भ्यां बुद्धिमद्भ्यः इति चतुर्थी। बुद्धिमतः बुद्धिमद्भ्यां बुद्धिमद्भ्यः इति पञ्चमी। बुद्धिमतः बुद्धिमद्भ्यां बुद्धिमद्भ्यः इति पञ्चमी। बुद्धिमतः बुद्धिमतोः बुद्धिमताम् इति षष्ठी। बुद्धिमतः बुद्धिमतोः बुद्धिमताम् इति षष्ठी। बुद्धिमति बुद्धिमतोः बुद्धिमत्सु इति सप्तमी। बुद्धिमति बुद्धिमतोः बुद्धिमत्सु इति सप्तमी। एषः शब्दः यथा धीमन् शब्द धीमत् शब्दः अस्ति तथैव बुद्धिमत् शब्दः अपि समानः, तस्यापि रूपाणि समानानि भवन्ति। अतः तथैव तत्र धनवत् शब्दः, भगवत् शब्दः, कृतवत् शब्दः अपि तथैव अस्ति। इदानीं पुनः एकं नूतनं शब्दं पठामः। दकारान्तः पुंलिङ्ग सुहृद् शब्दः। दकारान्त पुंलिङ्गः सुहृद् शब्दः। दकारान्त पुंलिङ्गः सुहृद् शब्दः। सुहृत् सुहृदौ सुहृदः इति प्रथमा। सुहृत् सुहृदौ सुहृदः इति प्रथमा। सुहृत् सुहृदौ सुहृदः इति प्रथमा। हे सुहृत् हे सुहृदौ हे सुहृदः इति संबोधना। हे सुहृत् हे सुहृदौ हे सुहृदः इति संबोधना। हे सुहृत् हे सुहृदौ हे सुहृदः इति संबोधना। सुहृदं सुहृदौ सुहृदः इति द्वितीया। सुहृदं सुहृदौ सुहृदः इति द्वितीया। सुहृदं सुहृदौ सुहृदः इति द्वितीया। सुहृदा सुहृद्भ्यां सुहृद्भिः इति तृतीया। सुहृदा सुहृद्भ्यां सुहृद् इति तृतीया। सुहृदा सुहृद्भ्यां सुहृद्भिः इति तृतीया। सुहृदे सुहृद्भ्यां सुहृद्भ्यः इति चतुर्थी। सुहृदे सुहृद्भ्यां सुहृद्भ्यः इति चतुर्थी। सुहृदे सुहृद्भ्यां सुहृद्भ्यः इति चतुर्थी। सुहृदः सुहृद्भ्यां सुहृद्भ्यः इति पञ्चमी। सुहृदः सुहृद्भ्यां सुहृद्भ्यः इति पञ्चमी। सुहृदः सुहृद्भ्यां सुहृद्भ्यः इति पञ्चमी। सुहृदः सुहृदोः सुहृदाम् इति षष्ठी। सुहृदः सुहृदोः सुहृदाम् इति षष्ठी। सुहृदः सुहृदोः सुहृदाम् इति षष्ठी। सुहृदि सुहृदोः सुहृत्सु इति सप्तमी। सुहृदि सुहृदोः सुहृत्सु इति सप्तमी। सुहृदि सुहृदोः सुहृत्सु इति सप्तमी। समीचीनं। सुहृद् नाम कः अर्थः नाम मित्रम् इत्यस्मिन् अर्थे अस्ति। मित्रं फ्रेंड इत्यस्मिन् अर्थे एषः शब्दः अस्ति। मित्रम् इति शब्दः नपुंसि अस्ति, किन्तु सुहृद् शब्दः पुंलिङ्गे अस्ति। एषः शब्दः पुंलिङ्गे, मित्रशब्दः नपुंसि अस्ति।
अतः सुहृत् शब्दः एषः दकारान्तः पुंलिङ्ग शब्दः अस्ति। पुनः एकवारम् एतस्य अभ्यासं वयं कुर्मः। पुनः सुहृत् शब्दः यथा भवति एवमेव दिविषद् शब्दः, शास्त्रविद् शब्दः, तमोनुद् शब्दः, एते सर्वेपि शब्दाः सुहृत् शब्दवत् भवन्ति। तत्र शास्त्रविद् इति शब्दस्य अर्थः भवति यः शास्त्रं सम्पूर्णं जानाति सः शास्त्रविद् इति भवति। दिविषद् इति शब्दस्य अर्थः भवति देवः इत्यस्मिन् अर्थे भवति। एवमेव तमोनुद् इति शब्दस्य अन्धकारः इत्यस्मिन् अर्थे सामान्यतया भवति, नाम यः अन्धकारस्य नाशं करोति सः इत्यपि भवति। एतस्य अर्थः एवमस्ति। पुनः वयम् एकवारं सुहृद् शब्दं वदामः। दकारान्तः पुंलिङ्ग सुहृद् शब्दः। सुहृद् सुहृदौ सुहृदः इति प्रथमा। सुहृद् सुहृदौ सुहृदः इति प्रथमा। हे सुहृद् हे सुहृदौ हे सुहृदः इति संबोधना। सुहृदं सुहृदौ सुहृदः इति द्वितीया। सुहृदा सुहृद्भ्यां सुहृद्भिः इति तृतीया। सुहृदे सुहृद्भ्यां सुहृद्भ्यः इति चतुर्थी। सुहृदे सुहृद्भ्यां सुहृद्भ्यः इति चतुर्थी। सुहृदः सुहृद्भ्यां सुहृद्भ्यः इति पञ्चमी। सुहृदः सुहृद्भ्यां सुहृद्भ्यः इति पञ्चमी। सुहृदः सुहृदोः सुहृदाम् इति षष्ठी। सुहृदः सुहृदोः सुहृदाम् इति षष्ठी। सुहृदि सुहृदोः सुहृत्सु इति सप्तमी। सुहृदि सुहृदोः सुहृत्सु इति सप्तमी। समीचीनम्। सुहृदि सुहृदोः सुहृत्सु इति सप्तमी। एवं दकारान्तशब्दः सुहृद् शब्दः भवति। एवमेव वयम् इदानीं नकारान्तशब्दं पठामः। नकारान्तः पुंलिङ्ग आत्मन् शब्दः। पुंलिङ्गः आत्मन् शब्दः। नकारान्त पुंलिङ्गः आत्मन् शब्दः। आत्मा आत्मानौ आत्मानः इति प्रथमा। आत्मा आत्मानौ आत्मानः इति प्रथमा। आत्मा आत्मानौ आत्मानः इति प्रथमा। हे आत्मन् हे आत्मानौ हे आत्मानः इति संबोधना। हे आत्मन् हे आत्मानौ हे आत्मानः इति संबोधना। हे आत्मन् हे आत्मानौ हे आत्मानः इति संबोधना। आत्मानम् आत्मानौ आत्मानः इति द्वितीया। आत्मानम् आत्मानौ आत्मानः इति द्वितीया। आत्मानम् आत्मानौ आत्मानः इति द्वितीया। आत्मना आत्मभ्याम् आत्मभिः इति तृतीया। आत्मना आत्मभ्याम् आत्मभिः इति तृतीया। आत्मना आत्मभ्याम् आत्मभिः इति तृतीया। आत्मने आत्मभ्याम् आत्मभ्यः इति चतुर्थी। आत्मने आत्मभ्याम् आत्मभ्यः इति चतुर्थी। आत्मने आत्मभ्याम् आत्मभ्यः इति चतुर्थी। आत्मनः आत्मभ्याम् आत्मभ्यः इति पञ्चमी। आत्मनः आत्मभ्याम् आत्मभ्यः इति पञ्चमी। आत्मनः आत्मभ्याम् आत्मभ्यः इति पञ्चमी। आत्मनः आत्मनोः आत्मनाम् इति षष्ठी। आत्मनः आत्मनोः आत्मनाम् इति षष्ठी। आत्मनः आत्मनोः आत्मनाम् इति षष्ठी। आत्मनि आत्मनोः आत्मसु इति सप्तमी।
आत्मनि आत्मनोः आत्मसु इति सप्तमी आत्मनि आत्मनोः आत्मसु इति सप्तमी एव एषः शब्दः भवति आत्मन् शब्दः भवति नाम नकारान्तः पुंलिङ्गः आत्मन् शब्दः अस्ति एवमेव तर्हि एता यथा आत्मन् शब्दः अस्ति तथैव ब्रह्मन् शब्दः यज्वन् शब्दः सुपर्वन् शब्दः अध्वन् शब्दः एते शब्दाः अपि आत्मन् शब्दवत् भवन्ति तर्हि ब्रह्मन् शब्दस्य अर्थः अस्ति ब्रह्मा इत्यस्मिन् अर्थे अस्ति इतः पूर्वमपि वयम् एकं शब्दं पठितवन्तः कः शब्दः सः एकवारं स्मरन्तु पश्यामः ब्रह्मा इत्यस्मिन् अर्थे वयम् एकं शब्दं ऋकारान्तशब्दं पठितवन्तः धातृशब्दः धातृशब्दस्य अपि अर्थः भवति ब्रह्मा इति एषः न ब्रह्मन् इति पुंलिङ्गशब्दः अस्ति ब्रह्मन् नकारान्तशब्दः अत्र अस्ति एवमेव यज्वन् इति शब्दः एवमेव सुपर्वन् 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 नाम एतस्य अर्थः भवति देवः इत्यस्मिन्नेव अर्थे अस्ति अध्वन् इत्यस्य अर्थः भवति मार्गः इत्यस्मिन् अर्थे एषः शब्दः अस्ति एवमेव एषः आत्मन् शब्दः अत्र प्रथमाविभक्तेः रूपं दृष्ट्वा वयम् एषः शब्दः स्त्रीलिङ्गशब्दः इति भ्रमः भवति मनसि किन्तु एषः स्त्रीलिङ्गशब्दः नास्ति पुंलिङ्गशब्दः अस्ति आत्मन् नकारान्तशब्दः अस्ति आत्मा इति प्रथमाविभक्तौ भवति आत्मा इत्यस्य अर्थस्तु भवन्तः जानन्ति एव सेल्फ् इत्यस्मिन् अर्थे आत्मन् शब्दः अस्ति एवमेव वयम् इतोपि एकं नकारान्तशब्दं वयं पठामः गुणिन् शब्दः नकारान्तः पुंलिङ्ग गुणिन् शब्दः नकारान्तः पुंलिङ्गः गुणिन् शब्दः नकारान्तः पुंलिङ्गः गुणिन् शब्दः गुणी गुणिनौ गुणिनः इति प्रथमा गुणी गुणिनौ गुणिनः इति प्रथमा गुणी गुणिनौ गुणिनः इति प्रथमा हे गुणिन् हे गुणिनौ हे गुणिनः इति संबोधन हे गुणिन् हे गुणिनौ हे गुणिनः इति संबोधन हे गुणिन् हे गुणिनौ हे गुणिनः इति संबोधन गुणिनं गुणिनौ गुणिनः इति द्वितीया गुणिनं गुणिनौ गुणिनः इति द्वितीया गुणिनं गुणिनौ गुणिनः इति द्वितीया गुणिना गुणिभ्यां गुणिभिः इति तृतीया गुणिना गुणिभ्यां गुणिभिः इति तृतीया गुणिना गुणिभ्यां गुणिभिः इति तृतीया गुणिने गुणिभ्यां गुणिभ्यः इति चतुर्थी गुणिने गुणिभ्यां गुणिभ्यः इति चतुर्थी गुणिने गुणिभ्यां गुणिभ्यः इति चतुर्थी गुणिनः गुणिभ्यां गुणिभ्यः इति पञ्चमी गुणिनः गुणिभ्यां गुणिभ्यः इति पञ्चमी गुणिनः गुणिभ्यां गुणिभ्यः इति पञ्चमी गुणिनः गुणिनोः गुणीनाम् इति षष्ठी गुणिनः गुणिनोः गुणिनाम् इति षष्ठी गुणिनः गुणिनोः गुणिनाम् इति षष्ठी गुणिनि गुणिनोः गुणिषु इति सप्तमी गुणिनि गुणिनोः गुणिषु इति सप्तमी गुणिनि गुणिनोः गुणिषु इति सप्तमी गुणिन् नाम गुणः अस्मिन् अस्ति इति गुणी इति भवति अतः गुणी शब्दः एवमेव करिन् शब्दः धनिन् शब्दः शशिन् शब्दः शशिन् नाम चन्द्रः इत्यस्मिन् अर्थे करिन् नाम करिशब्दः नाम गजः इत्यस्मिन् अर्थे अस्ति धनिन् इति इत्यस्य अर्थः भवति वेल्ति इत्यस्मिन् अर्थे तस्य शब्दस्य प्रयोगः भवति अतः नकारान्तः पुंलिङ्गशब्दः अस्ति एकवारं वयं करिन् शब्दं वदामः नकारान्तः पुंलिङ्ग करिन् शब्दः नकारान्तः पुंलिङ्गः करिन् शब्दः करी करिणौ करिणः इति प्रथमा करी करिणौ करिणः इति प्रथमा हे करिन् हे करिणौ हे करिणः इति द्वितीया
हे करण हे करणो हे करिणः इति संबोधना करिणम करण हे करण करिणम करिणौ करिणः इति द्वितीया करिणम करिणौ करिणः इति द्वितीया करिणा करिण करिभ्यां करिभिः इति तृतीया करिणा करिभ्यां करिभिः इति तृतीया करिणे करिभ्यां करिभ्यः इति चतुर्थी करिणे करिभ्यां करिभ्यः इति चतुर्थी करिणः करिभ्यां करिभ्यः इति पञ्चमी करिणः करिभ्यां करिभ्यः इति पञ्चमी करिणः करिणोः करीणाम् इति षष्ठी करिणः करिणोः करिणाम् इति षष्ठी करिणि करिणोः करिषु इति सप्तमी करिणि करिणोः करिषु इति सप्तमी एवमेव धनिन् एवमेव शशिन् शब्दः पुंलिङ्गे भवति। एवमेव वयम् इतोपि एकं शब्दं पठामः, तकारान्तः पुंलिङ्ग महत् शब्दः। तकारान्त पुंलिङ्ग महत् शब्दः तकारान्त पुंलिङ्गः महत् शब्दः महान् महन्तौ महन्तः इति प्रथमा महान् महन्तौ महन्तः इति प्रथमा महान् महन्तौ महन्तः इति प्रथमा हे महन् हे महन्तौ हे महन्तः इति संबोधना हे महन् हे महन्तौ हे महन्तः इति संबोधना हे महन् हे महान्तौ हे महान्तः इति संबोधना महान्तं महन्तौ महतः इति द्वितीया महान्तं महान्तौ महतः इति द्वितीया महान्तं महान्तौ महतः इति द्वितीया महता महद्भ्यां महद्भिः इति तृतीया महता महद्भ्यां महद्भिः इति तृतीया महता महद्भ्यां महद्भिः इति तृतीया महते महद्भ्यां महद्भ्यः इति चतुर्थी महते महद्भ्यां महद्भ्यः इति चतुर्थी महते महद्भ्यां महद्भ्यः इति महतः महद्भ्यां महद्भ्यः इति पञ्चमी महतः महद्भ्यां महद्भ्यः इति पञ्चमी महतः महद्भ्यां महद्भ्यः इति पञ्चमी महतः महतोः महताम् इति षष्ठी महतः महतोः महताम् इति षष्ठी महतः महतोः महताम् इति षष्ठी महति महतोः महत्सु इति सप्तमी महति महतोः महत्सु इति सप्तमी महति महतोः महत्सु इति सप्तमी समीचीनं। महत् शब्दस्य अर्थः भवति सः श्रेष्ठः इत्यस्मिन् अर्थे, सः महान् अस्ति इति वयं यथा वदामः तस्मिन् अर्थे महत् शब्दः अस्ति। महत् शब्दः एषः नकारान्तः पुंलिङ्गशब्दः अस्ति महत् इति। एवमेव इतोपि एकं प्रसिद्धं शब्दं वयं पठामः, सर्वदा वयम् एतस्य प्रयोगं कुर्वन्तः भवामः, तस्य इदानीं स्मरणं कुर्मः। नकारान्तः पुंलिङ्ग राजन् शब्दः नकारान्त पुंलिङ्गः राजन् शब्दः नकारान्त पुंलिङ्गः राजन् शब्दः राजा राजानौ राजानः इति प्रथमा राजा राजानौ राजानः इति प्रथमा राजा राजानौ राजानः इति प्रथमा हे राजन् हे राजानौ हे राजानः इति संबोधना हे राजन् हे राजानौ हे राजानः इति संबोधना हे राजन् हे राजानौ हे राजानः इति संबोधना राजानं राजानौ राज्ञः इति द्वितीया राजानं राजानौ राज्ञः इति द्वितीया राजानं राजानौ राज्ञः इति द्वितीया राज्ञा राजभ्यां राजभिः इति तृतीया राज्ञा राजभ्यां राजभिः इति तृतीया राज्ञा राजभ्यां
राजने राजभ्याम राजभ्यः इति चतुर्थी। राजने राजभ्याम राजभ्यः इति चतुर्थी। राजने राजभ्याम राजभ्यः इति चतुर्थी। राज्ञः राजभ्याम राजभ्यः इति पञ्चमी। राज्ञः राजभ्याम राजभ्यः इति पञ्चमी। राज्ञः राजभ्याम राजभ्यः इति पञ्चमी। राज्ञः राज्ञोः राज्ञाम् इति षष्ठी। राज्ञः राज्ञोः राज्ञाम् इति षष्ठी। राज्ञः राज्ञोः राज्ञाम् इति षष्ठी। राज्ञी राजनी राज्ञोः राजसु इति सप्तमी। राज्ञी राजनी राज्ञोः राजसु इति सप्तमी। राज्ञी राजनी राज्ञोः राजसु इति सप्तमी। अत्र सप्तमी विभक्ति एकवचने रूपद्वयं भवति, राज्ञी राजनी इति रूपद्वयं भवति, समीचीनम्। एवमेव मूर्धन् शब्दः, तक्षन् शब्दः, सुनामन् शब्दः, पीवन् शब्दः, एते शब्दाः अपि राजन् शब्दवत् भवन्ति। मूर्धन् इति शब्दस्य अर्थः भवति प्रमुखः इत्यस्मिन् अर्थे, नाम हेड् इत्यस्मिन् अर्थे भवति। तक्षन् इत्यस्य अर्थः तक्षकः, नाम यः कार्पेण्टर् भवति तस्मिन् अर्थे तक्षन् इति शब्दः अस्ति। सुनामन् इति शब्दः यस्य नाम उत्तमं भवति, नाम यः यस्य नाम बहु सुन्दरं भवति तस्य, सः भवति सुनामन्, सुनामन् शब्दः, नाम गुड् नेम् इत्यस्मिन् अर्थे भवति। पीवन् इति शब्दस्य अर्थः भवति स्थूलकायः इत्यस्मिन् अर्थे पीवन् शब्दः अस्ति। एवम् एतान् शब्दान् वयम् अद्य पठितवन्तः। एते शब्दाः हलन्तशब्दाः सन्ति इति। एवमेव वयम् अन्यान् शब्दान् अपि अग्रिमायां कक्षायां वयं पुनः पठामः। एतान् वयम् एकवारं मननं कुर्मः। यदि मननं न कुर्मः अस्माकं बुद्धौ तद् न तिष्ठति। अतः एतान् शब्दान् अद्य वयं यावन्तान् शब्दान् पठितवन्तः तान् सर्वान् वयं मननं, प्रतिदिनं मननं कुर्मः। पुनः गतेषु दिनेषु यान् शब्दान् पठितवन्तः तानपि वयं प्रतिदिनं स्मरणं कुर्मः, नास्ति चेत् तेषामपि विस्मरणं भवति। वयं गतकक्षायाम् एतान् धातून् वयं पठितवन्तः, पुनरेकवारं तान् धातून् पठित्वा वयम् अग्रे गच्छामः। उभयपदी वर्तमानकाले लट्लकारः भिदिर् विदारणे भिनत्ति भिनन्ते। उभयपदी वर्तमानकाले लट्लकारः भिदिर् विदारणे भिनत्ति भिन्ते भिन्ते इति भवति। भिदिर् विदारणे भिनत्ति भिन्ते। भिदिर् विदारणे भिनत्ति भिन्ते। बिनत्ति बिन्तः बिन्दन्ति बिन्द बिनत्सि बिन्तः भिन्थ बिनद्मि बिनद्वः भिनद्मः। बिनत्ति बिन्तः बिन्दन्ति बिनत्सि बिन्तः भिन्थ बिनद्मि बिन्द्वः भिन्द्मः। बिनत्ति बिन्तः बिन्दन्ति बिन्द बिनत्सि बिन्तः बिन्थ बिनद्मि भिन्द्वः भिन्द्मः। बिनत्ति बिन्तः बिन्दन्ति बिनत्सि बिन्द बिन्तः बिन्थ बिनद्मि बिनद्वः भिन्द्वः। भिन्ते बिन्धन् बिन्धाते बिन्धते भिन्से बिन्धाथे बिन्ध बिन्ध्वे बिन्दे बिन्द्वहे बिन्द्महे। बिन्ते बिन्धाते बिन्धन्ते भिन्से बिन्धाथे बिन्ध्वे बिन्दे बिन्द बिन्द्वहे बिन्द्महे। बिन्ते बिन्दाते बिन्दते बिन्से बिन्दाथे बिन्ध्वे बिन्दे बिन्द्वहे बिन्द्महे। बिन्दे बिन्दाते बिन्दते बिन्से बिन्दाथे बिन्ध्वे
भिन्दे भिन्द्वहे भिन्द्वहे। समीचीनम्। एवमेव उभयपदी वर्तमानकाले लट्लकारः चिञ्चयने चिनोति चिनुते चिनोति चिनुतः चिन्वन्ति चिनोसि चिनुतः चिनुता चिनोमि चिनुवः चिन्मः चिनुमः चिन्मः। उभयपदी वर्तमानकाले लट्लकारः चिञ्चयने चिनोति चिनुते चिनोति चिनुतः चिन्वन्ति चिनोषि चिनुथः चिनुथ चिनोमि चिनुवः चिन्वः चिनुमः चिन्मः। चिनोति चिनुतः चिन्वन्ति चिनोसि चिनुथः चिनुथ चिनोमि चिनुवः चिन्वः चिनुमः चिन्मः। चिनोति चिनुतः चिन्वन्ति चिनोषि चिनुथः चिनुथ चिनोमि चिनुवः चिन्वः चिनुमः चिन्मः। चिनुते चिन्वाते चिन्वते चिनुसे चिन्वाथे चिनुद्वे चिन्वे चिनुवहे चिन्वहे चिनुमहे चिन्महे। चिनुते चिन्वाते चिन्वते चिनुषे चिन्वाथे चिनुद्वे चिन्वे चिनुवहे चिन्वहे चिनुमहे चिन्महे। चिनुते चिन्वाते चिन्वते चिनुषे चिन्वाथे चिनुद्वे चिन्वे चिनुवहे चिन्वहे चिनुमहे चिन्महे। चिनुते चिन्वाते चिन्वते चिनुषे चिन्वाथे चिनुद्वे चिन्वे चिनुवहे चिन्वहे चिनुमहे चिन्महे। उत्तमम्। एतावत् पर्यन्तं वयं लट्लकारस्य धातुन् वयं पठितवन्तः। नाम एतावन्तः एव धातवः इति न, इतोपि बहवः धातवः सन्ति। प्रधानतया एतान् धातून् वयं जानीमः चेत् व्यवहारार्थम् अलं भवति। अतः इदानीं वयं लोट्लकारस्य रूपाणि वयं पठामः। इदानीं वर्तमानकाले लट्लकारं वयं पठितवन्तः, इदानीं वयं लोट्लकारस्य रूपाणि वयं पठामः। तर्हि लोट्लकारस्य धातुः कस्मिन् अर्थे प्रयोगः भवति इति अहं ह्यः एव उक्तवान्। प्रार्थनायां भवति, सम्प्रश्ने भवन्ति, निमन्त्रणे, आमन्त्रणे, एव भिन्नभिन्न पञ्चसु अर्थेषु एतस्य प्रयोगः भवति। वयं सामान्यतया प्रार्थनायाम् इति स्वीकुर्मः। अहं वदामि, तथैव भवन्तः अनुवदन्तु। एतद् भवति एतस्य नाम लोट्लकारस्य प्रत्ययाः भवन्ति। एतान् वयं यदि मनसि मननं कुर्मः, केवलं धातुं योजयन्तः गच्छामः चेत् सरलतया वयं ज्ञातुम् एवमेव कण्ठस्थं कर्तुं शक्नुमः। अहं वदामि, तथैव द्विवारं वदामः। परस्मैपदी वर्तमानकाले प्रार्थनायां लोट्लकारः तु तात् ताम् अन्तु शून्यं तात् तं त आनि आव आम। परस्मैपदी प्रार्थनायां लोट्लकारः तु तात् ताम् अन्तु शून्यं तात् तं त आनि आव आम। परस्मैपदी प्रार्थनायां लोट्लकारः तु तात् ताम् अन्तु शून्यं तात् तं त आनि आव आम। समीचीनम्। अत्र शून्यम् इति अस्ति किल, तर्हि तत्र किं भवति नाम, तत्र धातुः यथा अस्ति तथैव भवति, पुनः तत्र किमपि न भवति। अधुना पठ इति अस्ति चेत् मूलधातुः, तर्हि पठ इत्येव अत्र भवति। पठ पठतात् इति भवति शून्यं, तत्र किमपि परिवर्तनं न भवति इति अस्ति। पुनः एकवारं पठामः। परस्मैपदी प्रार्थनायां लोट्लकारः तु तात् ताम् अन्तु शून्यं तात् तं त आनि आव आम। परस्मैपदी प्रार्थनायां लोट्लकारः तु तात् ताम् अन्तु शून्यं तात् तं त आनि आव आम। समीचीनम्। इदानीं वयम् एतान् धातुषु वयम् अधुना योजयामः, कथं भवति इति पश्यामः। परस्मैपदी प्रार्थनायां लोट्लकारः पठव्यक्तायां वाचि पठति। परस्मैपदी प्रार्थनायां लोट्लकारः पठव्यक्तायां वाचि पठति। पठतु पठतात् पठतां पठन्तु पठ पठतात् पठतं पठत पठानि पठाव पठामः। पठतु पठतात् पठतां पठन्तु पठ पठतात् पठतं पठत पठानि पठाव पठामः।
समीचीनम्। अत्र रूपद्वयं भवति, कुत्र प्रथमपुरुषे एकवचने पठतु पठतात् इति अस्ति, मध्यमपुरुषेपि तथैव पठ पठतात् इति भवति, रूपद्वयं भवति। पुनः उत्तमपुरुषे पठावः इति विसर्गः न भवति, पठाव पठाम इति भवति। पुनः एकवारं वयं वदामः पठतु पठतात् पठतां पठन्तु, पठ पठतात् पठतं पठत, पठानि पठाव पठाम। पठतु पठतात् पठतां पठन्तु, पठ पठतात् पठतं पठत, पठानि पठाव पठाम। समीचीनम्। इदानीं परस्मैपदी प्रार्थनायां लोट्लकारः रक्ष पालने रक्षति। परस्मैपदी प्रार्थनायां लोट्लकारः रक्ष पालने रक्षति। रक्षतु रक्षतात् रक्षतां रक्षन्तु, रक्ष रक्षतात् रक्षतं रक्षत, रक्षाणि रक्षाव रक्षाम। रक्षतु रक्षतात् रक्षतां रक्षन्तु, रक्ष रक्षतात् रक्षतं रक्षत, रक्षाणि रक्षाव रक्षाम। रक्षतु रक्षतात् रक्षतां रक्षन्तु, रक्ष रक्षतात् रक्षतं रक्षत, रक्षाणि रक्षाव रक्षाम। रक्षतु रक्षतात् रक्षतां रक्षन्तु, रक्ष रक्षतात् रक्षतं रक्षत, रक्षाणि रक्षाव रक्षाम। समीचीनम्। एवं पुनः एकं शब्दं धातुं पठामः। परस्मैपदी प्रार्थनायां लोट्लकारः दृशिर् प्रेक्षणे पश्यति। परस्मैपदी प्रार्थनायां लोट्लकारः दृशिर् प्रेक्षणे पश्यति। पश्यतु पश्यतात् पश्यतां पश्यन्तु, पश्य पश्यतात् पश्यतं पश्यत, पश्यानि पश्याव पश्याम। पश्यतु पश्यतात् पश्यतां पश्यन्तु, पश्य पश्यतात् पश्यतं पश्यत, पश्यानि पश्याव पश्याम। पश्यतु पश्यतात् पश्यतां पश्यन्तु, पश्य पश्यतात् पश्यतं पश्यत, पश्यानि पश्याव पश्याम। पश्यतु पश्यतात् पश्यतां पश्यन्तु, पश्य पश्यतात् पश्यतं पश्यत, पश्यानि पश्याव पश्याम। उत्तमम्। एवमेव परस्मैपदी प्रार्थनायां लोट्लकारः गम्रलगतौ गच्छति। गच्छतु गच्छतात् गच्छतां गच्छन्तु, गच्छ गच्छतात् गच्छतं गच्छत, गच्छानि गच्छाव गच्छाम। परस्मैपदी प्रार्थनायां लोट्लकारः गमलृगतौ गच्छति। गच्छतु गच्छतात् गच्छतां गच्छन्तु, गच्छ गच्छतात् गच्छतं गच्छत, गच्छानि गच्छाव गच्छाम। परस्मैपदी प्रार्थनायां लोट्लकारः गमलृगतौ गच्छति। गच्छतु गच्छतात् गच्छतां गच्छन्तु, गच्छ गच्छतात् गच्छतं गच्छत, गच्छानि गच्छाव गच्छाम। परस्मैपदी प्रार्थनायां लोट्लकारः गमलृगतौ गच्छति। गच्छतु गच्छतात् गच्छतां गच्छन्तु, गच्छ गच्छतात् गच्छतं गच्छत, गच्छानि गच्छाव गच्छाम। उत्तमम्। परस्मैपदी प्रार्थनायां लोट्लकारः पा पाने पिबति। पिबतु पिबतात् पिबतां पिबन्तु, पिब पिबतात् पिबतं पिबत, पिबानि पिबाव पिबाम। परस्मैपदी प्रार्थनायां लोट्लकारः पापाने पिबति। पिबतु पिबतात् पिबतां पिबन्तु, पिब पिबतात् पिबतं पिबत, पिबानि पिबाव पिबाम। परस्मैपदी प्रार्थनायां लोट्लकारः पापाने पिबति। पिबतु पिबतात् पिबतां पिबन्तु, पिब पिबतात् पिबतं पिबत, पिबानि पिबाव पिबाम। परस्मैपदी प्रार्थनायां लोट्लकारः पापाने पिबति। पिबतु पिबतात् पिबतां पिबन्तु, पिब पिबतात् पिबतात् पिबतं पिबत, पिबानि पिबाव पिबाम। उत्तमम्।
परस्मैपदी प्रार्थनायां लोट्लकारः ष्ठागतिनिवृत्तौ तिष्ठति तिष्ठतु तिष्ठता तिष्ठतां तिष्ठन्तु तिष्ठ तिष्ठता तिष्ठतं तिष्ठत तिष्ठानि तिष्ठाव तिष्ठाम। परस्मैपदी प्रार्थनायां लोट्लकारः ष्ठागतिनिवृत्तौ तिष्ठति तिष्ठतु तिष्ठता तिष्ठतां तिष्ठन्तु तिष्ठ तिष्ठता तिष्ठतं तिष्ठत तिष्ठानि तिष्ठाव तिष्ठाम। परस्मैपदी प्रार्थनायां लोट्लकारः ष्ठागतिनिवृत्तौ तिष्ठति तिष्ठतु तिष्ठता तिष्ठतां तिष्ठन्तु तिष्ठ तिष्ठता तिष्ठतं तिष्ठत तिष्ठानि तिष्ठाव तिष्ठाम। परस्मैपदी प्रार्थनायां लोट्लकारः ष्ठागतिनिवृत्तौ तिष्ठति तिष्ठतु तिष्ठता तिष्ठतां तिष्ठन्तु तिष्ठ तिष्ठता तिष्ठतं तिष्ठत तिष्ठानि तिष्ठाव तिष्ठाम। परस्मैपदी प्रार्थनायां लोट्लकारः नृति गात्रविक्षेपे नृत्यति नृत्यतु नृत्यतात् नृत्यतां नृत्यन्तु नृत्य नृत्यतात् नृत्यतं नृत्यत नृत्यानि नृत्याव नृत्याम। परस्मैपदी प्रार्थनायां लोट्लकारः नृति गात्रविक्षेपे नृत्यति नृत्यतु नृत्यतात् नृत्यतां नृत्यन्तु नृत्य नृत्यतात् नृत्यतं नृत्यत नृत्यानि नृत्याव नृत्याम। परस्मैपदी प्रार्थनायां लोट्लकारः नृति गात्रविक्षेपे नृत्यति नृत्यतु नृत्यतात् नृत्यतां नृत्यन्तु नृत्य नृत्यतात् नृत्यतं नृत्यत नृत्यानि नृत्याव नृत्याम। परस्मैपदी प्रार्थनायां लोट्लकारः नृति गात्रविक्षेपे नृत्यति नृत्यतु नृत्यतात् नृत्यतां नृत्यन्तु नृत्य नृत्यतात् नृत्यतं नृत्यत नृत्यानि नृत्याव नृत्याम। परस्मैपदी प्रार्थनायां लोट्लकारः भूसत्तायां भवति भवतु भवतात् भवतां भवन्तु भव भवतात् भवतं भवत भवानि भवाव भवाम। परस्मैपदी प्रार्थनायां लोट्लकारः भूसत्तायां भवति भवतु भवतात् भवतां भवन्तु भव भवतात् भवतं भवत परस्मैपदी प्रार्थनायां लोट्लकारः भूसत्तायां भवति भवतु भवतात् भवतां भवन्तु भव भवतात् भवतं भवत भवानि भवाव भवाम। परस्मैपदी प्रार्थनायां लोट्लकारः भूसत्तायां भवति भवतु भवतात् भवतां भवन्तु भव भवतात् भवतं भवत भवानि भवाव भवाम। उत्तमम्। परस्मैपदी प्रार्थनायां लोट्लकारः गै शब्दे गायति गायतु गायतात् गायतां गायन्तु गाय गायतात् गायतं गायत गायानि गायाव गायाम। परस्मैपदी प्रार्थनायां लोट्लकारः गै शब्दे गायति गायतु गायतात् गायतां गायन्तु गाय गायतात् गायतं गायत गायानि गायाव गायाम। परस्मैपदी प्रार्थनायां लोट्लकारः गै शब्दे गायति गायतु गायतात् गायतां गायन्तु गाय गायतात् गायतं गायत गायानि गायाव गायाम। परस्मैपदी प्रार्थनायां लोट्लकारः गै शब्दे गायति गायतु गायतात् गायतां गायन्तु गाय गायतात् गायतं गायत गायानि गायाव गायाम। उत्तमम्। परस्मैपदी प्रार्थनायां लोट्लकारः जी जये जयति जयतु जयतात् जयतां जयन्तु जय जयतात् जयतं जयत जयानि जयाव जयाम। परस्मैपदी प्रार्थनायां लोट्लकारः जी जये जयति
जयतो जयता जयतां जयन्तो जय जयता जयतम जयत जयानि जयावर्धयाम। परस्मैपदी प्रार्थनायां लोट्लकारः जी जये जयति जयतु जयता जयतां जयतु जयता जयतां जयन्तु जय जयता जयतं जयत जयानि जयावजयाम। परस्मैपदी प्रार्थनायां लोट्लकारः जी जये जयति जयतु जयता जयतां जयन्तु जय जयता जयतं जयत जयानि जयावजयाम। परस्मैपदी प्रार्थनायां लोट्लकारः दान दाने यच्छति यच्छतु यच्छतात यच्छतां यच्छन्तु यच्छ यच्छतात यच्छतं यच्छत यच्छानि यच्छावयच्छाम। परस्मैपदी प्रार्थनायां लोट्लकारः दान दाने यच्छति यच्छतु यच्छतात यच्छतां यच्छन्तु यच्छ यच्छतात यच्छतं यच्छत यच्छानि यच्छावयच्छाम। परस्मैपदी प्रार्थनायां लोट्लकारः दान दाने यच्छति यच्छतु यच्छतात यच्छतां यच्छन्तु यच्छ यच्छतात यच्छतं यच्छत यच्छानि यच्छावयच्छाम। परस्मैपदी प्रार्थनायां लोट्लकारः दान दाने यच्छति यच्छतु यच्छतात यच्छतां यच्छन्तु यच्छ यच्छतात यच्छतं यच्छत यच्छानि यच्छावयच्छाम। परस्मैपदी प्रार्थनायां लोट्लकारः इश इच्छायां इच्छति इच्छतु इच्छतात इच्छतां इच्छन्तु इच्छ इच्छतात इच्छतम इच्छत इच्छानि इच्छाव इच्छाम। परस्मैपदी प्रार्थनायां लोट्लकारः इश इच्छायां इच्छति इच्छतु इच्छतात इच्छतां इच्छन्तु इच्छ इच्छतात इच्छतम इच्छत इच्छानि इच्छाव इच्छाम। परस्मैपदी प्रार्थनायां लोट्लकारः इश इच्छायां इच्छति इच्छतु इच्छतात इच्छतां इच्छन्तु इच्छ इच्छतात इच्छतम इच्छत इच्छानि इच्छाव इच्छाम। परस्मैपदी प्रार्थनायां लोट्लकारः इश इच्छायां इच्छति इच्छतु इच्छतात इच्छतां इच्छन्तु इच्छ इच्छतात इच्छतम इच्छत इच्छानि इच्छाव इच्छाम। समीचीनम्। इतोपि एकं धातुं पठामः। परस्मैपदी प्रार्थनायां लोट्लकारः पृच्छ ज्ञीप्सायां पृच्छति पृच्छतु पृच्छतात पृच्छतां पृच्छन्तु पृच्छ पृच्छतात पृच्छतं पृच्छत पृच्छानि पृच्छाव पृच्छाम। परस्मैपदी प्रार्थनायां लोट्लकारः पृच्छ ज्ञीप्सायां पृच्छति पृच्छतु पृच्छतात पृच्छतां पृच्छन्तु पृच्छ पृच्छतात पृच्छतं पृच्छत पृच्छानि पृच्छाव पृच्छाम। परस्मैपदी प्रार्थनायां लोट्लकारः पृच्छ ज्ञीप्सायां पृच्छति पृच्छतु पृच्छतात पृच्छतां पृच्छन्तु पृच्छ पृच्छतात पृच्छतं पृच्छत पृच्छानि पृच्छाव पृच्छाम। परस्मैपदी प्रार्थनायां लोट्लकारः पृच्छ ज्ञीप्सायां पृच्छति पृच्छतु पृच्छतात पृच्छतां पृच्छन्तु पृच्छ पृच्छतात पृच्छतं पृच्छत पृच्छानि पृच्छाव पृच्छाम। पुनः एकं धातुं पठामः। परस्मैपदी प्रार्थनायां लोट्लकारः दंश दशने दशति दशतु दशतात् दशतां दशन्तु दश दशतात् दशतं दशत दशानि दशावदशाम। परस्मैपदी प्रार्थनायां लोट्लकारः दंश दशने दशति दशतु दशतात् दशतां दशन्तु दश दशतात् दशतं दशत दशानि दशावदशाम। परस्मैपदी प्रार्थनायां लोट्लकारः दंश दशने दशति दशतु दशतात् दशतां दशन्तु दश दशतात् दशतं दशत दशानि दशावदशाम। परस्मैपदी प्रार्थनायां लोट्लकारः दंश दशने दशति दशतु दशतात् दशतां दशन्तु
दश दशता दशतम दशता दशानि दशाव दशाम परस्मैपदी प्रार्थनायां लोट्लकारः रुह बीजजन्मनि प्रादुर्भावे च रोहति रोहतु रोहतात् रोहतां रोहन्तु रोह रोहतात् रोहतं रोहत रोहाणि रोहावरोहाम परस्मैपदी प्रार्थनायां लोट्लकारः रुह बीजजन्मनि प्रादुर्भावे च रोहतु रोहतात् रोहतां रोहन्तु रोह रोहतात् रोहतं रोहत रोहाणि रोहावरोहाम परस्मैपदी प्रार्थनायां लोट्लकारः रुह बीजजन्मनि प्रादुर्भावे च रोहति रोहतु रोहतात् रोहतां रोहन्तु रोह रोहतात् रोहतं रोहत रोहाणि रोहावरोहाम परस्मैपदी प्रार्थनायां लोट्लकारः रुह बीजजन्मनि प्रादुर्भावे च रोहति रोहतु रोहतात् रोहतां रोहन्तु रोह रोहतात् रोहतं रोहत रोहाणि रोहावरोहाम समीचीनम्। एवमेव भिन्नान् धातून् वयम् अग्रिमायां कक्षायां पठामः। अत्र एवमेव लोट्लकारे अन्येषामपि धातूनां परस्मैपदिनी एवमेव भवन्ति। अतः आदौ वयं तत्र परस्मैपदिनी विद्यमानान् प्रत्ययान् वयम् आदौ कण्ठस्थं कुर्मः। किमस्ति तु तात् ताम् अन्तु शून्यं तात् तं त आनि आव आम। एतस्य यदि वयं कण्ठस्थं कुर्मः सरलतया परस्मैपदिनी विद्यमानेभ्यः धातुभ्यः वयम् एतद् योजयित्वा सरलतया वक्तुं वयं शक्नुमः। अग्रिमां कक्षां यदा वयम् आगच्छामः तदा वयं सम्पूर्णं पुनः एकवारं पठित्वा आगच्छामः। इदानीं वयं शान्तिमन्त्रं वदामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः, शुभरात्रिः। अग्रिमायां कक्षायां वयं मेलिष्यामः। आगमनसमये अद्य वयं यान् शब्दान् यान् धातून् वयं पठितवन्तः तान् सर्वान् एकवारं मननं कृत्वा आगच्छामः। पूर्वं यान् शब्दान् धातून् पठितवन्तः तान्नपि एकवारं मननं कृत्वा वयम् अग्रिमां कक्षां प्रति आगच्छामः। धन्यवादः।